अकारान्तः पुल्लिङ्गः बालशब्दः प्रथमा एकवचनं बालः द्विवचनं बालौ बहुवचनं बालाः संबोधन प्रथमा हे बाला हे बालौ हे बालाः द्वितीया बालं बालौ बालान् तृतीया बालेन बालाभ्यां बालैः चतुर्थी बालाय बालाभ्यां बालेभ्यः पंचमी बालात् बालाभ्यां बालेभ्यः षष्ठी बालस्य बालयोः बालानां सप्तमी बाले बालयोः बालेषु इकारान्तः पुल्लिङ्गः कविशब्दः प्रथमा एकवचनं कविः द्विवचनं कवी बहुवचनं कवयः संबोधन प्रथमा हे कवे हे कवि हे कवयः द्वितीया कविं कवी कवीन् तृतीया कविना कविभ्यां कविभिः चतुर्थी कवये कविभ्यां कविभ्यः पंचमी कवेः कविभ्यां कविभ्यः षष्ठी कवेः कव्योः कवीनां सप्तमी कवौ कव्योः कविषु उकारान्तः पुल्लिङ्गः गुरुशब्दः प्रथमा एकवचनं गुरुः द्विवचनं गुरु बहुवचनं गुरवः संबोधन प्रथमा हे गुरु हे गुरु हे गुरवः द्वितीया गुरुं गुरु गुरून् तृतीया गुरुणा गुरुभ्यां गुरुभिः चतुर्थी गुरवे गुरुभ्यां गुरुभ्यः पंचमी गुरोः गुरुभ्यां गुरुभ्यः षष्ठी गुरोः गुर्वोः गुरूणां सप्तमी गुरौ गुर्वोः गुरुषु आकारान्तः स्त्रीलिङ्गः मालाशब्दः प्रथमा एकवचनं माला द्विवचनं माले बहुवचनं मालाः संबोधन प्रथमा हे माले हे माले हे मालाः द्वितीया मालां माले मालाः तृतीया मालया मालाभ्यां मालाभिः चतुर्थी मालायै मालाभ्यां मालाभ्यः पंचमी मालायाः मालाभ्यां मालाभ्यः षष्ठी मालायाः मालयोः मालानां सप्तमी मालायां मालयोः मालासु दकारान्तः अस्मद् शब्दः त्रिषु लिङ्गेषु समानः प्रथमा एकवचनम् अहं द्विवचनम् आवां बहुवचनं वयम् द्वितीया मम आवाम्नौ अस्मान् नः तृतीया मया आवाभ्याम् अस्माभिः चतुर्थी मह्यं मे आवाभ्यां नौ अस्मभ्यं नः पञ्चमी मत आवाभ्याम् अस्मद् षष्ठी मम मे आवयोः नौ अस्माकं नः सप्तमी मयि आवयोः अस्मासु पठधातु परस्मैपदि लट् प्रथमपुरुषः एकवचनं पठति द्विवचनं पठतः बहुवचनं पठन्ति मध्यमपुरुषः एकवचनं पठसि द्विवचनं पठतः बहुवचनं पठथ उत्तमपुरुषः पठामि पठावः पठामः पठधातु परस्मैपदि लङ् भूतकालं प्रथमपुरुषः एकवचनम् अपठत् द्विवचनम् अपठताम् बहुवचनम् अपठन् मध्यमपुरुषः अपठः
अपठतम अपठत, उत्तम पुरुषः अपठम अपठाव अपठाम। वंद धातु आत्मनेपदि लट्ट, वंदते वंदेते वंदन्ते, वंदसे वंदेधे वंदध्वे, वंदे वंदावहे वंदामहे। वंद धातोः आत्मनेपदि लङ् प्रथम पुरुषे एकवचनम् अवन्दता, द्विवचनम् अवन्देताम्, बहुवचनम् अवन्दन्त, मध्यम पुरुषः अवन्दधा अवन्देधाम् अवन्दध्वम्, उत्तम पुरुषः अवन्दे अवन्दावहि अवन्दामहि।